आयुरारोग्यादि प्राप्त्यर्थं ममात्मनः श्रुति स्मृति प्राणोक्त शास्त्रोक्त वेदोक्त प्राप्त्यर्थम आदिदैहिका अम्बे जयम्बालिके नमानयति पूर्वास्वाग्निशाम्बताध्यानमाध्याय ध्यानं समर्पयामि। पुनः हस्ते अक्षतपुष्पाणि गृहीत्वा वरुणं ध्यायेत। ॐ वरुणस्य ॐ भूर्वासावं वरुणाय नमः। विष्णुवाद्यावाहतकलशाधिष्ठातृदेवताभ्यो नमः। ध्याय ध्यानं समर्पयामि। पुनः हस्ते अक्षतपुष्पाणि गृहीत्वा षोडश मातृकां ध्यायेत। ॐ ॐ ॐ आयङ्गोः।